प्रिय भक्तों नमस्कार। गुप्त नवरात्रि के प्रथम दिन माँ काली की पूजा की जाती है। गुप्त नवरात्रि में माँ दुर्गा और उनकी 10 महाविद्याओं की विशेष पूजा की जाती है। गुप्त नवरात्रि को विशेष रूप से गुप्त साधनाओं के लिए जाना जाता है। 10 महाविद्याओं में माँ काली प्रथम रूप हैं। माँ काली जी का स्वरूप अत्यंत विकराल, अभयंकारी और मंगलकारी है। माँ काली का ये स्वरूप असुरों का नाश करने वाला है। यदि कोई व्यक्ति गुप्त नवरात्रि के दौरान माँ काली की पूजा करता है तो उसके ऊपर आसुरी शक्तियों का कोई असर नहीं होता है। माँ काली की पूजा करने वाले व्यक्ति को रूप, यश और जय की प्राप्ति होती है। समस्त सांसारिक बाधाएं खत्म हो जाती हैं। इस वीडियो के माध्यम से हम आपको माँ काली का मंत्र, स्तोत्र और कवच बता रहे हैं। श्रद्धा भाव से श्रवण करें। ओम ऐं ह्रीं क्लीं चामुंडायै विच्चे। अथ कालिका स्तोत्रम्। दधन्नेरन्तर्यादपि मलिनचर्यां सपदि यत् सपर्यां पश्यन् सन् विशतु सुरपुर्यां नरपशुः। पटान्वर्यान् वीर्या समहरद सूर्यान् समितिया जगद्धुर्या काली मम मनसि कुर्यान्निवसति। लसान्नासा मुक्ता निज चरण भक्तावन विधौ समुद्युक्ता रक्ताम्बुरुह दृगलक्ताधर पुटा अपि व्यक्ता व्यक्ता नियम नियम सक्ता शयशया जगद्धुर्या काली मम मनसि कुर्यान्निवसति। रणत्सन्मञ्जीरा खलदमन धीरातिरुचिरा स्फुरद्विद्युच्चीरा सुजन झषनीरायिततनुः विराजत कोटीरा विमलतर हीरा रणभृत जगद्धुर्या काली मम मनसि कुर्यान्निवसति। वसाना कौशेयं कमलनयना चन्द्रवदना दधाना कारुण्यं विपुल जघना कुन्दरदना पुनाना पापाद्या सपदि विबुधाना भवभयं जगद्धुर्या काली मम मनसि कुर्यान्निवसति। रथोतं सप्रेक्षा रणरणिकया मेरुशिखरात् समागाद्या रागान् झटिति यमुनागाधिपमसौ नगाधीश प्रेष्टा नगपतिसुता निरजरनुता जगद्धुर्या काली मम मनसि कुर्यान्निवसति। विलसन्नवरतनमालिका कुटिल श्यामल कुन्तलालिका नवकुमुकुम भव्य भालिकावतु सा मां सुखकृद्दिकालिका यमुना चलद्यमुना दुःखदवस्य देहिनाम् अमुना यदि वीक्षिता सुकृच्छमुना नाविधमातनोत्यहो अनुभूति सति प्राणपरित्राणपरायणा देवः कृतसपर्या सा काली कुर्याच्छुभानि। य इदं कालिका स्तोत्रं पठेत्तु प्रयतः शुचिः देवी सायुज्य भुकचेह सर्वान् कामान् वाप्नुयात्। अथ श्री कालिका कवचम्। श्री सदाशिव उवाच। कथितं परमं ब्रह्म प्रकृतिः स्तवनं महत् आद्यायः श्रीकालिकायाः कवचं शृणु साम्प्रतम्। त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः छन्दोऽनुष्टुप् देवता च आद्या काली प्रकीर्तिता। माया बीजं बीजमिति रमा शक्तिरुदाहृता। क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः। ह्रीमाद्या मे शिरः पातु श्रीं काली वदनं मम। हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा। नेत्रे पातु जगद्धात्री कर्णौ रक्ष्यतु शङ्करी। घ्राणं पातु महामाया रसनां सर्वमङ्गला। दन्तान् रक्षतु कौमारी। कपोलौ कमलालया ओष्ठाधरौ क्षमारक्षे चिबुकं चारुहासिनी ग्रीवां पायात् कुलेशानी ककुत पातु कृपामयी द्वौ बाहु बाहुदा रक्षेत् करौ कैवल्यदायिनी स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी पार्श्वे पायादपर्पणा मे कटिं मे कमठासना नाभौ पातु विशालाक्षी प्रजस्थानं प्रभावती ऊरो रक्षतु कल्याणी पादौ मे पातु पार्वती जय दुर्गामतु प्राणान् सर्वांगं सर्वसिद्धिदां रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च तत्सर्वं मे सदा रक्षेदाद्या काली सनातनी इति ते कथितं दिव्यं त्रैलोक्य विजयाभिधं कवचं कालिका देव्या आद्या यः परमाद्भुतं पूजाकाले पठेत्यस्तु आद्याधिकृतमानसः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। अथ कालिकास्तोत्रम्। दधन्नेरन्तर्यादपि मलिनचर्यां सपदि यत् सपर्यां पश्यन् सन् विशतु सुरपुर्यां नरपशुः पटान्वर्यान् वीर्या समहरद सूर्यान् समितिया जगद्धुर्या काली मम मनसि कुर्यान् निवसति लसान्नासा मुक्ता निज चरण भक्तावन विधौ समुद्युक्ता रक्ताम्बुरुह दृगलक्ताधरपुटा अपि व्यक्ता व्यक्ता नियम नियम सक्ताशयशया जगद्धुर्या काली मम मनसि कुर्यान् निवसति रणत्सन्मञ्जीरा खलदमन धीरातिरुचिर स्फुरद्विद्युच्चीरा सुजन झषनीरायिततनुः विराजत कोटीरा विमलतर हीरा रणभृत जगद्धुर्या काली मम मनसि कुर्यान् निवसति वसाना कौशेयं कमलनयना चन्द्रवदना दधाना कारुण्यं विपुल जघना कुन्दरदना पुनाना पापाद्या सपदि विबुधाना भवभयं जगद्धुर्या काली मम मनसि कुर्यान् निवसति ह्रधोतं सप्रेक्षा रणरणिकया मेरुशिखरात् समागाद्या रागान् झटिति यमुनागाधिपमसौ नगाधीश प्रेष्टा नगपतिसुता निरजरनुता जगद्धुर्या काली मम मनसि कुर्यान् निवसति विलसन्नवरतनमालिका कुटिलश्यामलकुन्तलालिका नवकुमुकुम भव्यभालिकावतु सा मां सुखकृद्दिकालिका यमुनाचलद्यमुना दुःखदवस्य देहिनाम् अमुना यदि वीक्षिता सुकृच्छमुना नाविधमातनोत्यहो अनुभूति सति प्राणपरित्राणपरायणा देवः कृतसपर्या सा काली कुर्याच्छुभानिनिहा। य इदं कालिकास्तोत्रं पठेत्तु प्रयतः शुचिः देवी सायुज्यभुकचेह सर्वान् कामान् वाप्नुयात्। अथ श्रीकालिका कवचम्। श्री सदाशिव उवाच। कथितं परमं ब्रह्म प्रकृतिः स्तवनं महत् आद्यायः श्रीकालिकायाः कवचं शृणु साम्प्रतम्। त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः छन्दोऽनुष्टुप् देवता च आद्या काली प्रकीर्तिता। माया बीजं बीजमिति रमा शक्तिरुदाहृता क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः। ह्रीमाद्या मे शिरः पातु श्रीं काली वदनं मम हृदयं क्रीं पराशक्तिः। पायात् कंठं परात्परा, नेत्रे पातु जगद्धात्री, कर्णौ रक्षतु शंकरी, घ्राणं पातु महामाया, रसनां सर्वमंगला, दन्तान् रक्षतु कौमारी, कपोलौ कमलालया, ओष्ठाधरौ क्षमा रक्षे, चिबुकं चारुहासिनी, ग्रीवां पायात् कुलेशानी, ककुत् पातु कृपामयी, द्वौ बाहु बाहुदा रक्षेत्, करौ कैवल्यदायिनी, स्कन्धौ कपर्दिनी पातु, पृष्ठं त्रैलोक्यतारिणी, पार्श्वे पायादपर्पणा मे, कटिं मे कमठासना, नाभौ पातु विशालाक्षी, प्रजस्थानं प्रभावती, ऊरो रक्षतु कल्याणी, पादौ मे पातु पार्वती, जय दुर्गावतु प्राणान्, सर्वांगं सर्वसिद्धिदां, रक्षाहीनं तु यत्स्थानं, वर्जितं कवचेन च, तत्सर्वं मे सदा रक्षेदाद्या काली सनातनी, इति ते कथितं दिव्यं त्रैलोक्य विजयाभिधं कवचं कालिका देव्या आद्या यः परमाद्भुतं, पूजा काले पठेत्यस्तु आद्याधिकृतमानसः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। अथ कालिका स्तोत्रम्। दधन्नैरन्तर्यादपि मलिनचर्यां सपदि यत् सपर्यां पश्यन् सन् विशतु सुरपुर्यां नरपशुः, पटान्वर्यान् वीर्या समहरद सूर्यान् समितिया, जगद्धुर्या काली मम मनसि कुर्यान्निवसति, लसान्नासा मुक्ता निज चरण भक्तावन विधौ, समुद्युक्ता रक्ताम्बुरुह दृगलक्ताधरपुटा, अपि व्यक्ता व्यक्ता नियम नियम सक्ताशयशया, जगद्धुर्या काली मम मनसि कुर्यान्निवसति, रणत्सन्मञ्जीरा खलदमन धीरातिरुचिर, स्फुरद्विद्युच्चीरा सुजन झषनीरायिततनुः, विराजत कोटीरा विमलतर हीरा रणभृत, जगद्धुर्या काली मम मनसि कुर्यान्निवसति, वसाना कौशेयं कमलनयना चन्द्रवदना, दधाना कारुण्यं विपुल जघना कुन्दरदना, पुनाना पापाद्या सपदि विबुधाना भवभयं, जगद्धुर्या काली मम मनसि कुर्यान्निवसति, रथोतं प्रेक्षा रणरणिकया मेरुशिखरात्, समागाद्या रागान् झटिति यमुनागाधिपमसौ, नगाधीश प्रेष्ठा नगपतिसुता निरजरनुता, जगद्धुर्या काली मम मनसि कुर्यान्निवसति, विलसन्नवरतनमालिका कुटिल श्यामल कुन्तलालिका, नवकुमुकुम भव्य भालिकावतु सा मां सुखकृद्दिकालिका, यमुना चलद्यमुना दुःखदवस्य देहिनाम्, अमुना यदि वीक्षिता सुकृच्छमुना नाविधमातनोत्यहो, अनुभूति सति प्राण परित्राण परायणा, देवः कृत सपर्या सा काली कुर्याच्छुभानि। य इदं कालिका स्तोत्रं पठेत्तु प्रयतः शुचिः, देवी सायुज्य भुक्चेह सर्वान् कामान् वाप्नुयात्। अथ श्री कालिका कवचम्। श्री सदाशिव उवाच। कथितं परमं ब्रह्म प्रकृतिः स्तवनं महत्, आद्यायः श्रीकालिकायाः कवचं शृणु साम्प्रतम्। त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः, छन्दोऽनुष्टुप् देवता च आद्या काली प्रकीर्तिता। माया बीजं बीजमिति रमा शक्तिरुदाहृता, क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः। ह्रीमाद्या मे शिरः पातु श्रीं काली वदनं मम। हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा। नेत्रे पातु जगद्धात्री कर्णौ रक्ष्यतु शङ्करी। घ्राणं पातु महामाया रसनां सर्वमङ्गला। दन्तान् रक्षतु कौमारी कपोलौ कमलालया। ओष्ठाधरौ क्षमा रक्षे चिबुकं चारुहासिनी। ग्रीवां पायात् कुलेशानी ककुत् पातु कृपामयी। द्वौ बाहु बाहुदा रक्षेत् करौ कैवल्यदायिनी। स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी। पार्श्वे पायादपर्पणा मे कटिं मे कमठासना। नाभौ पातु विशालाक्षी प्रजस्थानं प्रभावती। ऊरो रक्षतु कल्याणी पादौ मे पातु पार्वती। जय दुर्गामतु प्राणान् सर्वांगं सर्वसिद्धिदां। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च। तत्सर्वं मे सदा रक्षेदाद्या काली सनातनी। इति ते कथितं दिव्यं त्रैलोक्य विजयाभिधं। कवचं कालिका देव्या आद्या यः परमाद्भुतं। पूजाकाले पठेत्यस्तु आद्याधिकृतमानसः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। अथ कालिकास्तोत्रम्। दधन्नेरन्तर्यादपि मलिनचर्यां सपदि यत् सपर्यां पश्यन् सन् विशतु सुरपुर्यां नरपशुः। पटान्वर्यान् वीर्या समहरद सूर्यान् समितिया। जगद्धुर्या काली मम मनसि कुर्यान्निवसति। लसान्नासा मुक्ता निज चरण भक्तावनविधौ। समुद्युक्ता रक्ताम्बुरुह दृगलक्ताधरपुटा। अपि व्यक्ता व्यक्ता नियम नियम सक्ताशयशया। जगद्धुर्या काली मम मनसि कुर्यान्निवसति। रणत्सन्मञ्जीरा खलदमन धीरातिरुचिर। स्फुरद्विद्युच्चीरा सुजन झषनीरायिततनुः। विराजत कोटीरा विमलतर हीरा रणभृत। जगद्धुर्या काली मम मनसि कुर्यान्निवसति। वसाना कौशेयं कमलनयना चन्द्रवदना। दधाना कारुण्यं विपुल जघना कुन्दरदना। पुनाना पापाद्या सपदि विबुधाना भवभयम्। जगद्धुर्या काली मम मनसि कुर्यान्निवसति। ह्रधोतं सप्रेक्षा रणरणिकया मेरुशिखरात्। समागाद्या रागान् झटिति यमुनागाधिपमसौ। नगाधीश प्रेष्टा नगपतिसुता निरजरनुता। जगद्धुर्या काली मम मनसि कुर्यान्निवसति। विलसन्नवरतनमालिका कुटिलश्यामलकुन्तलालिका। नवकुमुकुम भव्यभालिकावतु सा मां सुखकृद्दिकालिका। यमुनाचलद्यमुना दुःखदवस्य देहिनाम्। अमुना यदि वीक्षिता सुकृच्छमुना नाविधमातनोत्यहो। अनुभूति सति प्राणपरित्राणपरायणा। देवः कृतसपर्या सा काली कुर्याच्छुभानि। य इदं कालिकास्तोत्रं पठेत्तु प्रयतः शुचिः। देवी सायुज्य भुकचेह सर्वान् कामान् वाप्नुयात्। अथ श्रीकालिका कवचम्। श्री सदाशिव उवाच। कथितं परमं ब्रह्म प्रकृतिः स्तवनं महत्। आद्यायः श्रीकालिकायाः कवचं शृणु साम्प्रतम्। त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः छन्दोऽनुष्टुप् देवता च आद्या काली प्रकीर्तिता माया बीजं बीजमिति रमा शक्तिरुदाहृता क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः ह्रीमाद्या मे शिरः पातु श्रीं काली वदनं मम हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा नेत्रे पातु जगद्धात्री कर्णौ रक्ष्यतु शङ्करी घ्राणं पातु महामाया रसनां सर्वमङ्गला दन्तान् रक्षतु कौमारी कपोलौ कमलालया ओष्ठाधरौ क्षमा रक्षे चिबुकं चारुहासिनी ग्रीवां पायात् कुलेशानी ककुत् पातु कृपामयी द्वौ बाहु बाहुदा रक्षेत् करौ कैवल्यदायिनी स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी पार्श्वे पायादपर्पणा मे कटिं मे कमठासना नाभौ पातु विशालाक्षी प्रजस्थानं प्रभावती ऊरो रक्षतु कल्याणी पादौ मे पातु पार्वती जय दुर्गावतु प्राणान् सर्वांगं सर्वसिद्धिदां रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च तत्सर्वं मे सदा रक्षेदाद्या काली सनातनी इति ते कथितं दिव्यं त्रैलोक्य विजयाभिधं कवचं कालिका देव्या आद्या यः परमाद्भुतं पूजाकाले पठेत्यस्तु आद्याधिकृतमानसः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। अथ कालिका स्तोत्रम्। दधन्नेरन्तर्यादपि मलिनचर्यां सपदि यत् सपर्यां पश्यन् सन् विशतु सुरपुर्यां नरपशुः पटान्वर्यान् वीर्या समहरद सूर्यान् समितिया जगद्धुर्या काली मम मनसि कुर्यान्निवसति लसान्नासा मुक्ता निजचरण भक्तावनविधौ समुद्युक्ता रक्ताम्बुरुहदृगलक्ताधरपुटा अपि व्यक्ता व्यक्ता नियम नियम सक्ताशयशया जगद्धुर्या काली मम मनसि कुर्यान्निवसति रणत्सन्मञ्जीरा खलदमन धीरातिरुचिर स्फुरद्विद्युच्चीरा सुजन झषनीरायिततनुः विराजत कोटीरा विमलतर हीरा रणभृत जगद्धुर्या काली मम मनसि कुर्यान्निवसति वसाना कौशेयं कमलनयना चन्द्रवदना दधाना कारुण्यं विपुल जघना कुन्दरदना पुनाना पापाद्या सपदि विबुधाना भवभयं जगद्धुर्या काली मम मनसि कुर्यान्निवसति ह्रधोतं सप्रेक्षा रणरणिकया मेरुशिखरात् समागाद्या रागान् झटिति यमुनागाधिपमसौ नगाधीश प्रेष्टा नगपतिसुता निरजरनुता जगद्धुर्या काली मम मनसि कुर्यान्निवसति विलसन्नवरतनमालिका कुटिलश्यामलकुन्तलालिका नवकुमुकुम भव्यभालिकावतु सा मां सुखकृद्दिकालिका यमुनाचलद्यमुना दुःखदवस्य देहिनाम् अमुना यदि वीक्षिता सुकृच्छमुना नाविधमातनोत्यहो अनुभूति सति प्राणपरित्राणपरायणा देवः कृतसपर्या सा काली कुर्याच्छुभानिः। य इदं कालिका स्तोत्रं पठेत्तु प्रयतः शुचिः देवी सायुज्य भुकचेह सर्वान् कामान् वाप्नुयात्। अथ श्रीकालिका कवचम्। श्री सदाशिव उवाच। कथितं परमं ब्रह्म प्रकृतिः स्तवनं महत्। आद्यायः श्रीकालिकायाः कवचं शृणु साम्प्रतम्। त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः। छन्दोऽनुष्टुप् देवता च आद्या काली प्रकीर्तिता। माया बीजं बीजमिति रमा शक्तिरुदाहृता। क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः। ह्रीमाद्या मे शिरः पातु श्रीं काली वदनं मम। हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा। नेत्रे पातु जगद्धात्री कर्णौ रक्ष्यतु शङ्करी। घ्राणं पातु महामाया रसनां सर्वमङ्गला। दन्तान् रक्षतु कौमारी कपोलौ कमलालया। ओष्ठाधरौ क्षमा रक्षे चिबुकं चारुहासिनी। ग्रीवां पायात् कुलेशानी ककुत् पातु कृपामयी। द्वौ बाहु बाहुदा रक्षेत् करौ कैवल्यदायिनी। स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी। पार्श्वे पायादपर्पणा मे कटिं मे कमठासना। नाभौ पातु विशालाक्षी प्रजस्थानं प्रभावती। ऊरो रक्षतु कल्याणी पादौ मे पातु पार्वती। जय दुर्गावतु प्राणान् सर्वांगं सर्वसिद्धिदां। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च। तत्सर्वं मे सदा रक्षेदाद्या काली सनातनी। इति ते कथितं दिव्यं त्रैलोक्य विजयाभिधं। कवचं कालिका देव्या आद्यायः परमाद्भुतं। पूजाकाले पठेत्यस्तु आद्याधिकृतमानसः।